सप्तोत्तरशततमः सर्गः। आदित्यहृदयं ततो युद्धोपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाकृतो दृष्ट्वा युद्धायमुपसमुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीद्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वान् हरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषस्तेजस्वी रश्मिभावनः येष देवासुरगणान् लोकान् पाति गभस्तिभिः येष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दनदः कालो यमः सोमो यः पाम्पतिः पितरो वसवः साध्या ह्यश्विनो मरुतो मनोः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिद्वश्च सहस्राचिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनशम्भुस्पृष्टा मार्ताण्डकोंशमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋग्यजुस्सामपारकः घनवृष्टिरपां मित्रो विन्द्यवीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्व महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसाम् अपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वायगिरये पश्चिमाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमिघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः ताप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येषु सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सुकृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कच्छिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं एतत्त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रेतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य ततोऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सूरगणमध्यगतो वचस्त्वरेति इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे आदित्यहृदयन्नाम सप्तोत्तरशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।